इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः तथा च अमेरिकीय राष्ट्रिय गुप्तचर विभागस्य निदेशिकायाः तुलसी गवार्ड इत्येतस्याः मध्ये अद्य वाशिंग्टन डीसी नगरे द्वयोः राष्ट्रयोः मध्ये गुप्तचर सहकारं सुदृढीकर्तुं चर्चा जाता। वाशिंग्टन डीसी इत्यत्र अद्य राष्ट्रपतिना डोनाल्ड ट्रम्पेन सह प्रधानमन्त्री नरेन्द्र मोदी द्विपक्षीय वार्ताः करिष्यति। 24,200 वक्फ विधेयकम् अभिलक्ष्य संयुक्त समितेः प्रतिवेदनम् अद्य विपक्षस्य विरोधस्य मध्ये राज्यसभायाः पुरः स्थापितम्। आगामिषु दिनेषु विविधाः राष्ट्रिय निवृत्ति वित्त योजनाः एकछत्रे आनेतुं प्रशासनस्य कार्यं कुर्वन्नस्ति। भारत ऋतु विभागेन अरुणाचल प्रदेशे, असम राज्ये, मेघालये च श्वः पर्यन्तं निम्नवृष्ट्या सह हिमपातस्य च पूर्वानुमानं प्रकटितमस्ति। अपि च भारतीय सुपर लीग पादकन्दुक क्रीडायाम् अद्य जमशेदपुर नगरस्य JRD टाटा क्रीडा संकुले नॉर्थ ईस्ट यूनाइटेड FC दलं जमशेदपुर FC इत्येतं दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी वाशिंग्टन डीसी इत्यत्र अमेरिकायाः राष्ट्रपतिना डोनाल्ड ट्रम्पेन सह सीमित प्रतिनिधिमण्डल स्तरयोः प्रारूपे द्विपक्षीय वार्तां करिष्यति। श्री मोदी अमेरिकायाः प्रशासनस्य वरिष्ठजनैः, व्यापारिक नेतृभिः, भारतीय समुदायस्य सदस्यैः च सह वार्तां करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी फ्रांसस्य सफल यात्रायाः अनन्तरम् अद्य प्रातःकाले वाशिंग्टन नगरं सम्प्राप्तवान्। अमेरिकादेशे भारतस्य राजदूतः विनय मोहन क्वात्रा, अन्ये च अधिकारिणः विमानस्थानके प्रधानमन्त्रिणं मोदिनं स्वागतं कृतवन्तः। भारतीय समुदायस्य सदस्याः ब्लेयर हाउस इत्यस्मात् बहिः मिलित्वा श्री मोदीवर्यस्य स्वागतम् अकुर्वन्। श्री मोदी अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प वर्यस्य द्वितीय कार्यकालस्य उद्घाटनस्य अनन्तरं संयुक्त राज्यामेरिका देशस्य कतिपयेषु विश्वनेतृषु अन्यतमः अस्ति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः तथा च अमेरिकीय राष्ट्रिय गुप्तचर विभागस्य निदेशिकायाः तुलसी गवार्ड इत्येतस्याः मध्ये अद्य वाशिंग्टन डीसी नगरे द्वयोः राष्ट्रयोः मध्ये गुप्तचर सहकारं सुदृढीकर्तुं चर्चा जाता। चर्चा द्वैपाक्षिक गुप्तचर सहकारं वर्धितुं, विशेषतः आतंकवाद निरोधे, आन्तर्जालिकापराध सुरक्षायाम्, उदयोन्मुख विभीषिकासु सामरिक गुप्तचर आदान प्रदाने च विषयेषु केन्द्रिता अस्ति। सुरक्षितं, स्थिरं, नियम आधारितं च अन्ताराष्ट्रिय व्यवस्थायाः प्रति स्वस्य प्रतिबद्धतां पुनः दृढीकर्तुं तौ पारस्परिक हितस्य क्षेत्रीय वैश्विक विकास विषये अपि चर्चान् आदान प्रदानम् अकुरुताम्। विमानपत्तनात् अवतरणानन्तरं सामाजिक सञ्चारपटले श्री मोदी अवदत् यत् सः अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्पेन सह मिलितुं भारत अमेरिका समग्र वैश्विक सामरिक सहभागितां निर्मातुं च उत्सुको वर्तते इति। 24,200 वक्फ विधेयकम् अभिलक्ष्य संयुक्त समितेः प्रतिवेदनम् अद्य विपक्षस्य विरोधस्य मध्ये संसदः द्वयोः सदनयोः पुरः स्थापितम्। अपराह्ने 2 स्थगनानन्तरं यदा लोकसभा पुनः आरब्धा तदा संयुक्त समितेः अध्यक्षा जगदम्बिका पॉल सदने प्रतिवेदनम् उपस्थापितवती। विपक्षी सदस्याः कोलाहलं कृतवन्तः। इतः प्राक् विधेयकेऽस्मिन् विपक्षी दलानां कोलाहल कारणात् लोकसभा मध्याह्नं 2 यावत् स्थगितमासीत्। आगामिषु दिनेषु विविधाः राष्ट्रिय निवृत्ति वित्त योजनाः एकछत्रे आनेतुं प्रशासनं कार्यं कुर्वन्नस्ति। अद्य राज्यसभायां पूरक प्रश्नानाम् उत्तरं ददता केन्द्रीय मन्त्रिणा डॉक्टर मनसुख मंडाविया इत्यनेन उक्तं यत् जनानां कृते, विशेषतया असंघटित क्षेत्रेषु स्थितानां कृते नैकाः निवृत्ति वित्त योजनाः उपलभ्यन्ते। एतासु योजनासु अटल पेंशन योजना, पीएम श्रमिक मंथनम, पीएम श्रम योगी मंथनम च सम्मिलिताः सन्ति।
ईपीएफओ में जो एनरोलमेंट होते हैं उसके भी लाभार्थी, उसको तो ऑलरेडी पेंशन मिल रहा है। ऐसे लोगों की संख्या 78,000 से 80 लाख के आगे पीछे है। वैसे ही अटल पेंशन योजना है, आज तक 5.55 करोड़ लोग अटल पेंशन योजना के साथ जुड़े हुए हैं और 3,000 से 5,000 तक की पेंशन सिक्योरिटी देते हैं। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। श्रोतारः, सम्प्रति महाकुम्भ वार्ताः। सामाजिक सञ्चारपटलस्य निरीक्षणावधौ उत्तरप्रदेशस्य आरक्षकैः एतादृशानि 7 सामाजिक सञ्चारपटलानि समीभूतानि, यानि पुरातनमेकं दृश्यश्रव्यचलच्चित्रं महाकुम्भेन सह योजयित्वा मिथ्यावार्ताः प्रसारयन्ति स्म। आरक्षकैः स्पष्टीकृतं यत् एतत् दृश्यश्रव्यचलच्चित्रं वस्तुतः 21-2000 गाजीपुरस्य सम्बद्धं वर्तते, यत्र नगरस्य नदीतीरे मृतशरीराणि प्राप्तानि आसन्। आरक्षिबलेन कथितं यत् ते राज्यप्रशासनस्य आरक्षकाणां च छविं कलुषितं कुर्वन्ति, सहैव समाजे द्वेषमपि प्रसारयन्ति। अस्मिन् विषये प्रयागराजस्य कोटवाली कुम्भमेलकारक्षकस्थानके प्रकरणं पञ्जीकृतमस्ति। एतत् मिथ्यादृश्य श्रव्य चलच्चित्रम् अनावरणं कुर्वन् आरक्षकाः स्पष्टीकृतवन्तः यत् एतत् महाकुम्भेन सह भ्रामकतया सम्बद्धम्। कुम्भमेलकारक्षकाणाम् आधिकारिकपटलेन अपि एतस्य निराकरणं कृतम्। प्रशासनेन स्पष्टीकृतं यत् महाकुम्भ सम्बद्धां कस्यापि भ्रामक सूचनां न सोढुं शक्यते। ये सामाजिक सञ्चार पटलमाध्यमेषु उपश्रुतिं प्रसारयन्ति तेषां विरुध्य कठोरं विधिकार्यं भविष्यति। संस्कृतवार्ता कक्षतः ऋचा झा। अद्य सम्पूर्णे विश्वे विश्व रेडियो दिवसः आमन्यते। प्रतिवर्षं फरवरी मासस्य 13 दिनाङ्के आचर्यमाणस्य अस्य दिवसस्य उद्देश्यं रेडियो इत्येतस्य महत्त्वविषये जागरूकतायाः वर्धनं वर्तते। अस्य वर्षस्य विषयो वर्तते रेडियो ऋतुदशा परिवर्तनं च। प्रधानमन्त्रिणा नरेन्द्रमोदिना विश्व रेडियो दिवसावसरे शुभकामनाः प्रदत्ताः। सूचना प्रसारण सचिवः संजय जाजू अद्य नवदिल्ल्याम् अस्य वर्षस्य रेडियो महत्त्वस्य विषये उद्घाटनं कृतवान्। अस्मिन् अवसरे श्रीजाजूवर्यः उक्तवान् यत् आकाशवाणी विश्वस्य बृहत्तमासु प्रसारण संस्थासु अन्यतमा अस्ति। अस्मिन् वर्षे आकाशवाण्याः महानिदेशिका डॉक्टर प्रज्ञा पालिवाल गौड़ उक्तवती यत् आकाशवाणी सर्वदा ऋतुदशा परिवर्तन विषये जनानां कृते जागरूकतोत्पादनाय प्रतिबद्धा अस्ति। भूकम्पस्य समाह्वान निवृत्ति तन्त्रं सुदृढं कर्तुं बहुपक्षीय रणनीतिं स्वीक्रियते इति अद्य प्रशासनेन उक्तम्। पूरक प्रश्नानाम् उत्तरं ददता पृथ्वी विज्ञान मन्त्रिणा डॉक्टर जितेन्द्रेण उक्तं यत् प्रशासनेन हिमालये अन्यत्र च पूर्व संचेतना प्रणाली स्थापिताः सन्ति। मन्त्री अवदत् यत् यद्यपि भूकम्पस्य पूर्वमेव पूर्वानुमानं कर्तुं सर्वदा न शक्यते, तथापि प्रशासनं समाह्वानान् निवारणाय प्रौद्योगिक्यादि उपयोगं कुर्वन् अस्ति। भारत ऋतु विभागेन अरुणाचल प्रदेशे, असम राज्ये, मेघालये च श्वः पर्यन्तं निम्नवृष्ट्या सह हिमपातस्य च पूर्वानुमानं प्रकटितमस्ति। सहैव अद्य अरुणाचल प्रदेशस्य केषुचित् भागेषु अत्यधिक वृष्टेः सम्भावनापि प्रकटिता अस्ति। भारतीय सुपर लीग पादकन्दुक क्रीडायाम् अद्य जमशेदपुर नगरस्य JRD टाटा क्रीडा संकुले नॉर्थ ईस्ट यूनाइटेड FC दलं जमशेदपुर FC इत्येतं दलं सम्मुखीकरिष्यति। द्वन्द्वं सायं 7:30 आरप्स्यते। इति वार्ताः।